वृणां हरणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मयावः तां मावह जातवेदो लक्ष्मीमनपकामनीं यस्यां हिरण्यं विन्देयं गावस्वं पुरुषालः अश्वपूर्वां रथमध्यां हस्तिनादप्रमोदनीं श्रियं देवीमुपह्वये श्रीर्मादेवी जुसुतां कां सोऽस्मितां हिरण्यप्राकारां मार्गां ज्वलन्तीं त्रपतां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामियोपह्वये श्रियां चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मनीं शरणं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिगातो वनस्पतिस्थो रक्षोतविल्लः तस्य फलानि तपसा नुदन्तु मायात्राशाश्चवाह्यामलक्ष्मी उपैतु मां देवसखा कीर्तिश्च मणिनासः प्रादुर्भूतोऽस्म्यास्तेऽस्मिन् कीर्तिवृद्धिं ददातु मे क्षुप्तिपाशाकलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वाणिर्विमेन्द्रः गन्धद्वारां दुराधरसां नित्यपुष्टां करीषणीम् ईश्वरीं सर्वभूतानां कामयोपह्वये श्रियां मनसा काममाकूतिं वाचा सत्यमसीमहि वसूनां रूपमन्यस्य मयि श्रीश्वेतां विसः कर्दमेन प्रणया भूता मयि सम्भवकर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु सिग्धानि जिग्रीतव समे गृहे निच देवी मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्रां व्याकरणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां मावह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽस्मान् विद्येयं पुरुषारः या शुचिप्रयतो भूत्वा द्वियादाजमन्वः श्रियः पञ्चदशर्षं च श्रीकामां सततं जपेत्।